श्रीबालास्तवराजः। अस्य श्रीबालास्तवराजस्तोत्रस्य श्रीमृत्युञ्जयऋषिः ककुच्छन्दः श्रीबालादेवता क्लीं बीजं सौः शक्तिं ऐं कीलकं भोगमोक्षार्थे जपे विनियोगः करन्यासः ऐं अङ्गुष्ठाभ्यां नमः क्लीं तर्जनीभ्यां नमः सौः मध्यमाभ्यां नमः ऐं अनामिकाभ्यां नमः क्लीं कनिष्ठिकाभ्यां नमः सौः करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः ऐं हृदयाय नमः क्लीं शिरसे स्वाहा सौः शिखायै वषट् ऐं कवचाय हुं क्लीं नेत्रत्रयाय वौषट् सौः अस्राय फट् भूर्भुवस्वरोम् इति दिग्बन्धः ध्यानम् अक्षपुस्तधरां रक्तां वराभयकराम्बुजां चन्द्रमुण्डां त्रिनेत्रां च ध्यायेद्ज्वालां फलप्रदाम् ऐं त्रैलोक्यविजयायै हुं फट् क्लीं त्रिगुणरहितायै हुं फट् सौः सर्वैश्वर्यदायिन्यै हुं फट् नाथः परतरा सिद्धिर्नाथः परतरा गतिः नाथः परतरो मन्त्रः सत्यं सत्यं वदाम्यहं रक्तां रक्तक्षदां तीक्ष्णां रक्तपां रक्तवाससीं स्वरूपां रत्नभूषां च ललजिह्नां परां भजे त्रैलोक्यजननीं सिद्धां त्रिकोणस्थां त्रिलोचनां त्रिवर्गफलदां शान्तां वन्दे बीजत्रयात्मिकां श्रीबालां वारुणीप्रीतां बालार्ककोटिद्योतिनां वरदां बुद्धिदां श्रेष्ठां वामाचारप्रियां भजे चतुर्भुजां चारुनेत्रां चन्द्रमौलिं कपालिनीं तचुषष्टियोगिनिशां वीरवन्दां भजाम्यहं कौलिकां कलतत्त्वस्थां कौलावाराङ्कवाहनां कौसुम्बवर्णां कौमारीं कवर्मधारिणीं भजे द्वादशाश्वररूपायै नमस्तेस्तु नमो नमः नमो नमस्ते बालायै कारुण्यायै नमो नमः विद्याविद्याद्यविद्यायै नमस्तेस्तु नमो नमः विद्याराज्ञै महादेव्यै शिवायै सततं नमः ऐं बालायै विद्महे क्लीं त्रिभुवनेश्वर्यै धीमहि सौः तन्नो देवी प्रचोदयात् ऐं बालायै स्वाहा द्वादशान्तालयां श्रेष्ठां षोडशाधारगां शिवां पच्चेन्द्रियस्वरूपाख्यां भूयो भूयो नमाम्यहं ब्रह्मविद्यां ब्रह्मरूपां ब्रह्मज्ञानप्रदायिनीं वसुप्रदां वेदरूपां वन्दे बालां शुभाननाम् अघोरां भीषणा माद्यामनन्तोपरि संस्थितां देवदेवेश्वरीं भद्रां श्रीबालां प्रणमाम्यहं भवप्रियां भवाधारां भगरूपां भगप्रियां भयानकां भूतदात्रीं भूदेवपूजितां भजे अकारादिच्छकारान्तां क्लीं बाक्षरात्मिकां परं वन्दे वन्दे महामायां भवभव्यभयापहां नाडीरूप्यै नमस्तेस्तु धातुरूप्यै नमो नमः जीवरूप्यै नमस्यामि ब्रह्मरूप्यै नमो नमः नमस्ते मन्त्ररूपायै पीठगायै नमो नमः सिंहासनेश्वरी तुभ्यं सिद्धिरूप्यै नमो नमः नमस्ते मातृरूपिण्यै नमस्ते भैरवप्रिये नमस्ते चोपपीठायै बालायै सततं नमः योगेश्वर्यै नमस्तेस्तु योगदायै नमो नमः योगनिद्रास्वरूपिण्यै बालादेव्यै नमो नमः सुपुण्याय नमस्तेस्तु सुशुद्धायै नमो नमः सुगुह्यायै नमस्तेस्तु बालादेव्यै नमो नमः इति इदं स्तवराजाख्यं सर्वस्तोत्रोत्तमुत्तमं ये पठन्ति महेशानि पुनर्जन्म न विद्यते सर्वपापहरं पुण्यं सर्वस्फोटविनाशकं सर्वसिद्धिप्रदं श्रेष्ठं भोगैश्वर्यप्रदायकं भूर्भुवस्वरोम् इति दिग्वोमकः इति श्रीबालास्तवराजः।